श्रीमद्भागवत महापुराणं द्वितीयस्कन्धः दशमोऽध्यायः 10வது अध्यायं पुराण इलकनं कूरुदल्। श्रीशुक उवाच अत्र सर्गो विसर्गश्च स्थानं पोषणमूर्तयः मन्वन्तरेशानुकताः निरोधो मुक्तिराश्रयः दशमस्य विशुद्ध्यर्थं नवानामिह लक्षणं वर्णयन्ति महात्मानः श्रुतेनार्थेन चाञ्जसा भूतमातेन्द्रियधियां जन्मसर्ग उदाहृतः ब्रह्मणो गुणवैषम्याद्विसर्गः पौरुषस्मृतः स्थितिर्वैकुण्ठविजयः पोषणं तदनुग्रहः मन्वन्तराणि सद्धर्म ऊतयः कर्मवासना अवतारानुचरितं हरेश्चास्यानुवर्तिना सतामीशकथाः प्रोक्ताः नानाख्यानोपबृंहिताः निरोधोऽस्यानुशयनम् आत्मनः सह शक्तिभिः मुक्तिर्हित्वान्यथा रूपं स्वरूपेण व्यवस्थितिः आभासश्च निरोधश्च यतश्चाद्यवसीयते स आश्रयः परं ब्रह्म परमात्मेति शब्द्यते योऽध्यात्मिकोऽयं पुरुषः सोऽसावेवादिदैविकः यस्तत्रो भयविच्छेदः पुरुषो ह्याधिभौतिकः एकमेकतरा भावे यदा नोपलभामहे तृतीयं तत्र यो वेद स आत्मा स्वाश्रयाश्रयः पुरुषोऽण्डं विनिर्भित्य यदासौ स विनिर्गतः आत्मनो अयनम् अन्विच्छन् अपोस्राक्षीशुचिः तास्मवात्सीत् स्वसृष्टासु सहस्रपरिवत्सरान् येन नारायणो नाम यदापः पुरुषोद्भवाः द्रव्यं कर्म च कालश्च स्वभावो जीव एव च यदनुग्रहतः सन्ति न सन्ति यत् उपेक्षया एको नानात्वमन्विच्छन् योगतल्पात् समुत्थितः वीर्यं हिरण्मयं देवो मायया व्यसृजत् त्रिधा अधिदैवमथात्यात्मम् अधिभूतमिति प्रभुः यतैकं पौरुषं वीर्यं त्रिधा भिद्यत तच्छृणु अन्तःशरीर आकाशात् पुरुषस्य विचेष्टतः ओजस्सहो बलं जज्ञे ततः प्राणो महान्नसुः अनुप्राणन्ति यं प्राणाः प्राणन्तं सर्वजन्तुषु अपानन्दमपानन्ति नरदेवमिवानुगाः प्राणेन क्षिपता शुदृढो अन्धरा जायते प्रभोः पिपासतो जक्षतश्च प्राङ्मुखं निरभिद्यत मुखतस्तालुनिर्भिन्नं जिह्वा तत्रोपजायते ततो नानारसो जज्ञे जिह्वया योऽधिगम्यते विवक्षोर्मुखतो भूम्नो वह्निर्वाग्व्याहृतं तयोः जले वै तस्य शुचिरं निरोधः समजायत नासिके निरभिद्येतां दोधूयति न भस्वति तत्र वायुर्गन्धवहो घ्राणो नसि जिगृक्षतः यदात्मनि निरालोकम् आत्मानं च दिदृक्षतः निर्भिन्ने ह्यक्षिणी तस्य ज्योतिश्चक्षुर्गुणग्रहः बोध्यमानस्य ऋषिभिः आत्मनस्तज्जिगृक्षतः कर्णौ च निरभिद्येतां दिशः श्रोत्रं गुणग्रहः वस्तुनो मृदुकाठिन्य लघुघुर्वोष्णशीतता
जिगृक्षतस्त्वं निर्भिन्ना तस्यां रोममहीरुहाः तत्र चान्तर्बहिर्वातस्त्वचा लब्धगुणो वृतः हस्तौरुहतुस्तस्य नानाकर्मचिकीर्षया तयोस्तु बलमिन्द्रश्च आधानमुभयाश्रयं गतिं जिगीषतः पादौ रुरुहादेभिकामिकां पद्भ्यां यज्ञस्वयं हव्यं कर्मभिः क्रियते नृभिः निरभित्यत शिष्णो वै प्रजानन्तामृतार्तिनः उपस्थ आसीत् कामानां प्रियं तदुभयाश्रयम् उत्सिसृक्षोर्धातुमलं निरभित्यत वै गुतं ततः पायुस्ततो मित्र उत्सर्ग उभयाश्रयः आसिसृप्सोः पुरः पुर्यानाभिद्वारमपानतः तत्रापानस्ततो मृत्युः पृथक्त्वम् उभयाश्रयम् आदित्सोरन्नपानानाम् आसन् कुक्ष्यन्त्रनाढयः नद्यः समुद्राश्च तयोः तुष्टिः पुष्टिस्तदाश्रये निधित्यासोरात्ममायायां हृदयं निरभित्यत ततो मनस्ततश्चन्द्रः सङ्कल्पः काम एव च त्वक्चर्म मांसरुधिरं ये धोमज्जास्ति धातवः भूम्यप्तेजोमया सप्त प्राणो व्यामाम्भुवायुभिः गुणात्मकानीन्द्रियाणि भूतादिप्रभवा गुणाः मनः सर्वविकारात्मा बुद्धिर्विज्ञानरूपिणी एतद्भगवतो रूपं स्थूलं ते व्याहृतं मया मह्यादिभिश्चावरणैरष्टभिर्बहिरावृतम् अतः परं सूक्ष्मतमम् अव्यक्तं निर्विशेषणम् अनादिमध्यनिधनं नित्यं वाङ्मनसः परम् अमोनि भगवद्रूपे मया ते अनुवर्णिते उभे अपि न गृह्णन्ति माया सृष्टे विपश्चितः स वाच्यवाचकतया भगवान् ब्रह्मरूपधृक् नामरूपक्रिया धत्ते सकर्मा कर्मकः परः प्रजापतीन् मनून् देवान् ऋषीन् पितृगणान् पृथक् सिद्धचारणगन्धर्वान् विद्यात्रासुरगुह्यकान् किन्नराप्सरसो नागान् सर्पान् किं पुरुषोरगान् मातृरक्षः पिशाचांश्च प्रेत भूतविनायकान् कूष्माण्डोन्मादवेताळान् यातुधानान् ग्रहान् अपि खगान् मृगान् पशून् वृक्षान् गिरीन् नृपसरीसृपान् विविधाश्चतुर्विधा येन्ये जलस्थलनभौकसः कुशला मिश्राः कर्मणां गतयस्विमाः सत्वं रजस्तम इति तिस्रः सुरनृनारकाः तत्राप्येकैकशो राजन् भिद्यन्ते घतयस्त्रिधा यदैकैकतरोऽन्याभ्यां स्वभाव उपहन्यते स एवेदं जगद्धाता भगवान् धर्मरूपधृक् पुष्णाति स्थापयन् विश्वं तिर्यं नरसुरात्मभिः ततः कालाग्निरुद्रात्मा यत्सृष्टमिदमात्मनः सन्नियच्छति कालेन घनानीकमिवानिलः इत्थं भावेन कथितो भगवान् भगवत्तमः एतं भावेन हि परं द्रष्टुमर्हन्ति सूरयः नास्य कर्मणि जन्मादौ परस्यानुविधीयते कर्तृत्वप्रतिषेधार्थं माययारोपितं हि तत् अयं तु ब्रह्मणः कल्पः सविकल्प उदाहृतः
विधिः साधारणो यत्र सर्गाः प्राकृतवैकृताः परिमाणं च कालस्य कल्पलक्षणविग्रहं यथा पुरस्तात् व्याख्यास्ये पाद्मं कल्पमतो शृणु। शौनक उवाच यदाहनो भवान् सूतक्षक्ता भागवतोत्तम चचार तीर्थानि भुवस्त्यक्त्वा बन्धून् सुदस्त्यजान् कुत्र कौशारवेस्तस्य संवादोऽत्यात्मसंश्रितः यद्वा स भगवांस्तस्मै पृष्टस्तत्त्वमुवाचः ब्रूहिणस्तदितं सौम्य विदुरस्य विचेष्टितं बन्धुध्यागनिमित्तं च तथैवागतवान् पुनः। सूत उवाच राज्ञा परीक्षितो पृष्टो यदवोचन्महामुनिः तद्भोभिधास्ये शृणुत राज्ञः प्रश्नानुसारतः। ते श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे पुरुषसंस्थानुवर्णनं नाम 10मोऽध्यायः। हरे नमः हरे नमः हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। श्रीकृष्णार्पणमस्तु।